नमः शंभवे नमयो भवे नमः शंकराय नमयस्कराय च शिवाय च शिवतराय च श्री विद्यांबायै नमः। स्नानं समर्पयामि दध्यास्नपयामि पवित्रावरुणो अगारुजण्डिष्णोरस्तष्टवाजिनः सुरभिनो मुखाकरत्रण आयोगो शतारिषद शंभवे नमयो भवे नमः शंकराय कराय नमयस्कराय नमः शिवाय च शिवतराय च इति दध्यास्नपयामि समयामि शुक्रमसिञ्चोतिरसि तेजोसि देवो सवितोत्पन्नात्क्षेत्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः तमयो भवे च नमः शंकराय तमयस्कराय च नमः शिवाय च शिवतराय च राज्येन स्नपयामि मधुवातारुताय ते मधुक्षरन्ति सिन्धवः माध्वेर्न सन्तोषति मधुनक्तमतोषसि मधुमत्पार्थिवगोरजः मधुज्योरस्सु नः पिता मधुमान्नो वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वेर्गावो भवन्तु नः। नमः शंभवे नमयो भवे नमः शंकराय नमयस्कराय नमः शिवाय च शिवतराय च इति मथुना स्नपयामि स्वादुप्रभस्य दिव्याय जन्मने स्वादुरिन्द्राय सुगमे तन्मे स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागो अदाभ्या इति शर्करा शर्करेण स्नपयामि नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च फलनेर्या फला पुष्पायाच्च पुष्पिणी बृहस्पति प्रसूतास्तानो मञ्चन्दगोहसः शंभवे च मयो भवे च नमः शंकराय कराय च मयस्कराय च नमः शिवाय च शिवतराय च इति फलोदकेन स्नपयामि।